व्रजे प्रसिद्धं नवनीतचौरं गोपाङ्गनानां चदुकुलचौरम् अनेकजन्मार्जितपापचौरं चौराग्रगण्यं पुरुषं नमामि। श्रीराधिकाया हृदयस्य चौरं नवाम्बुदश्यामलकान्तिचौरं स्वदाश्रितानां च समस्तचौरं चौराग्रगण्यं पुरुषं नमामि। अकिञ्चनीकृत्य पदाश्रितं य करोति भिक्षुं पथिगेहहीनं केनापि आहो भीषणाचरदृक् दृष्टो श्रुतो वा न जगत्त्रयेऽपि। यदीयनामापि हरति अशेषं गिरिप्रसारान् अपि पापराशिन् आश्चर्यरूपो ननु चारयेदृग् दृष्टो श्रुतो वा न मया कदापि। धनं च मानं च तथेन्द्रियाणि प्राणांश्च हृत्वा मम सर्वम् एव पलायसे कुत्र धृतोऽद्यचौर त्वं भक्तिदम्नसि मया निरुद्धा। छिन्नसि घोरं यमपाशबन्धं भिन्नसि भिन्नं भवपाशबन्धं छिन्नसि सर्वस्य समस्तबन्धं नैवात्मनो भक्तिकृतं तु बन्धम्। मन्मानसे तामसराशि घोरे कारागृहे दुःखमये निबद्धा लभस्व हे चौर हरे चिराय स्वचौरदोषोचितमेव दण्डम्। कारागृहे वस सदा हृदये मदीये मद्भक्तिपाशा दृढबन्धन निश्चल सन्। त्वं कृष्ण हे प्रलयकोटि शतान्तरेऽपि सर्वस्व चौर हृदयान् नहि मोचयामि।